महाकाय सर्वकार्येषु सर्वदा ओम ओम मातुमदाशी गर्भधम ओम स्वस्ति इंद्र विद्रसमस्मति नभुवा विश्वविद्या स्वस्ति नकात्वष्टमी स्वस्ति नकुलकुलि ददातु विगतसमुत्तरं शुभं देवा कौमिदे पूजकमाया दिवा मानव हरि ओम तत्सत्पय विद्यापय विद्यन्तरिक्षपय धापयस्वति वर्धिष सन्तुपय विश्वराजविश्वीननं ते তো হাত করে একটু থেকে পুলিশদের মাত্র মাত্র ओम विष्णवे नमः। विष्णवे नमः। ओम चंद्रमा सुजात साक्षी सूर्योदय ओम चंद्रमा चंद्रमा देवता वसुभो देवता रुद्रो देवता आदित्य देवता मरुतो देवता विशेष देवता देवता बृहस्पति देवता देवता वरुण देवता देव शांति शांति पृथ्वी शांति राख शांति हृदय शांति वनस्पति शांति विष्णु शांति ब्रह्म शांति सर्व शांति साम शांति शांति देव शांति साम शांति देवी साम शांति देवी विश्वानि देव सबै दुरितानि पराशुभ यद् भूम तत्र असार अशुभ यतेन देव सवितं जिज्ञाय मुपर्महे तेन दिव्या यत भतेन भतेन मानव ओम विषदेवाय कान्हो प्रतिष्ठ एक कान्हो प्रतिष्ठ ओम हाथ लगा लो यहाँ पर कामो प्रतिष्ठ ओम जेज्ञो यत्रयम जेज्ञो यत्रैतेन प्रतिष्ठानां जेज्ञो यत्रैता यज्ञेन सन्ते सर्व प्रतिष्ठा भवन्ति। ओम ओम हरि ओम नारायणं ओम हरि ओम तत्सत् नारायणायै नमः। छोड़ अब इनको थोड़ा सा हाथ में जल ले लो, उसमें से जल ले और कोई ऊपर वाला ले लो, उल्टी हाथ में सीधे हाथ में रखो, सीधे हाथ में इधर इधर लाओ पता कर दे दो मुझे हाथ धरो। हाथ को ऐसे रखो, ठीक है। हाँ हरिओम तत्सत बोलो, हरिओम तत्सत हरिओम तत्सत हरिओम तत्सत हरिओम तत्सत हरिओम तत्सत सुनो। हरिओम तत्सत भागवत महापुरुषे विज्ञानी प्रवर्तमान शिक्षिकानि परमद्वितीय अपराधे श्री श्वेतवाराकल्पे वै सप्तमन्ता अष्टाविंशतितमे कलियुगे कलियुगस्य कलि प्रथमचरणे जगद्दिव्ये भारतवर्षे भरतखण्डे आर्यतन आर्य परमतैकां प्रदेशान्तरदेशे गङ्गा यमुना तटे गङ्गा च यमुना च दिल्ली नामनगरे रोहिणी क्षेत्रे यपुनिवसी परासी मन्दिर प्राङ्गणे हनुमान सन्निधौ सन्निधौ कलियुगे कलियुग जम्बूदिवालये भरतखण्डे यथोक्त फलप्राप्ति कामना सिद्ध्यार्थे वर्तमान यथा नाम संवत्सरे।